शुतलेन स्नानं आचमनीयं जलं समर्पयामि। जगदन्त्रे गुणात्मिका नवदुर्गाभ्यै नमः। घ्यौ दिग्भ्यः स्वाहा। घृतस्नानं समर्पयामि। जगदम्बा नवदुर्गादेवी आदिशक्ति नमः। घृतस्नानं शुद्ध जलेन जल। ओम देव सत्वा सवितो शतलेन स्नानं आचमनीयं जलं समर्पयामि। महा ओम मधुवातारिताय मधुक्षरति तव मातृण सन्तभति मधुस्नानं जगदम्बा नवदुर्गादेवी मधुस्नानं शुद्ध जल शुद्धलेन स्नानं आचमनीयं जलम। ओम हरि ओम निकामिनी व्रजनिवारिकतो हलपति ओम भोगदेह संतां सुगंध जलेन आचमनीयं जलं समर्पयामि। दशभ्रान्ति चीनी स्नानार्थं प्रतिगीतां शर्करा स्नान शुद्ध जल शुद्धलेन स्नान आचमनीयं जलं समर्पयामि। पंचामृतो पंचनद्यो सरस्वती सरस्वती भवत्सरितमिदं स्नानं पंचामृत स्नानं शुद्ध जल शुद्धलेन स्नानं आचमनीयं जलं समर्पयामि। दशभ्रान्ति चंदन जलं तान्यन्तरकन्द्र स्थापयति खदि सोमराज विद्यमान लक्ष्मण दामोच्यत गन्धोदकेन स्नानं शुद्ध जल शुद्धजलेन स्नानान्ते आचमनीयं जलं समर्पयामि। जगदम्बा नवदुर्गादेव्यै नमः। गुलाब जलं हरि ओम निकामि निकामिना प्रजन्यवारि खत फलपतियो हदेव चन्द्रां जोक्षमनः कलवरां सुगन्धजलेन शुद्ध जल शुद्धलेन स्नानान्ते आचमनीयं जलं समर्पयामि। ल माथिबाट जल चढाउनुहरू हरि ओम जल चढाइदिनु। ओम दशवरान्ते ल श्रृङ्गी ल्याउनुहोस्, श्रृङ्गीमा सतिया बनाउनु अगाडि छ। ओम हरि ओम अभिषेक पात्राय नमः, श्रृङ्गी पात्राय नमः। सकल पूजनार्थ गन्धम अक्षतान् पुष्पाणि समर्पयामि। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे भनेर है सबैलाई। ल एउटाले घन्टी बजाउने। ओम हरि ओम गणानन्त्वा गणपतिवामये प्रियाणन्त्वा प्रियपतिगो आविनिधिनान्त्वा निधिपतिगो हवामय स्वभावयानि गर्भद्वाम्बे अम्बिकं बालिके नमः। देवासिनीमा हरि ओम सहस्रश्रीकापुरुषः सहस्राक्षः सहस्रपातः सहोविंशः ततिष्ठदशाङ्गुलं।